ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमस्ते यतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। श्रूयते? हरि ओम्। श्रूयते। भवत्यः कथं सन्ति? उत्तमः सन्ति। उत्तमः अस्मि। उत्तमः अस्मि। उत्तमाः स्मः। वयम् उत्तमाः स्मः अथवा अहम् उत्तमा अस्मि। सम्यक्। पठनं चलति? अहम् उत्तमा अस्मि। आं महोदय। श्रूयते? स्पष्टं श्रूयते? समस्या भवति? आम्, कापि समस्या नास्ति, स्पष्टरूपेण श्रूयते। स्पष्टं श्रूयते? आं महोदय, स्पष्टं श्रूयते। आं महोदय। पठनं चलति? आं महोदय। चलति? भवन्तः वाक्यपरिवर्तनं ज्ञातवन्तः? संस्कृते वाच्यपरिवर्तनं क्रियते। आं महोदय। ज्ञातवत्यः सन्ति? आं महोदय। सम्यक्। कुत्र? अत्रैव वर्गे अभवत् वा? आं महोदय। कः पाठितवान् अस्ति? शुभदेव महोदय वा? वासुदेव महोदय। शुभदेव वासुदेव महोदयः पाठितवान्। आं महोदय। स्क्रीन् दृश्यते खलु? आं दृश्यते। अद्य वयं आदौ एकं पदं पठामः, तदनन्तरं कानिचन वाक्यानि पश्यामः। नाम कानिचन कर्तृवाच्यवाक्यानि अहं ददामि। भवत्यः तेषां वाक्यानां कर्मवाच्यतया अथवा भाववाच्यतया परिवर्तनं करिष्यन्ति। कर्तुमर्हन्ति खलु? हरि ओम्। आम्।
साधु शोभनम्। इतोपि नाम एकां वार्तां दातुम् इच्छामि। भवत्यः जानीयुः अहं नाम केभ्यश्चित् दिवसेभ्यः पूर्वं देहल्यां गतवान् खलु। तत्र अनौपचारिकसंस्कृतशिक्षकत्वेन तत्र ट्रेनिङ्ग् आसीत् मम। न जानामि महोदय। जानन्ति खलु? न ज्ञायते वा? प्रतिवर्षं देहली केन्द्रीयसंस्कृतविश्वविद्यालयः अस्ति खलु। आम्। देहल्यां राष्ट्रीयसंस्कृतसंस्थान, यस्य पूर्वं नाम आसीत् सेण्ट्रल् संस्कृत यूनिवर्सिटी इति इदानीं नाम अस्ति तस्य। तैः एकः कार्यक्रमः सञ्चाल्यते। कार्यक्रमस्य नाम अस्ति अनौपचारिकसंस्कृतशिक्षक इति कार्यक्रमः। नाम केषुचित् यथा IIT मध्ये, टेक्नोलॉजी कॉलेज मध्ये, मेडिकल कॉलेज मध्ये, IIM इंस्टिट्यूशन मध्ये सर्वत्र एतैः संस्कृतकेन्द्रं सञ्चाल्यते। नाम तत्रत्यानां छात्राणां कृते संस्कृतसम्भाषणं शिक्ष्यते। तत्र अहं परीक्षां दत्तवान् आसम्। परीक्षायाम् उत्तीर्य तत्र अहं तैः एकं ट्रेनिङ्ग् आसीत्। तत्रापि अहं गतवान्। इदानीं मम जायिनिङ्ग् लेटर् आगतमस्ति। तदस्ति मम आगतमस्ति ओडिशायाम् अस्ति मम केन्द्रं कटक् मध्ये। भवतां प्रीत्या मम एका प्राप्तिः जाता अस्ति। कुत्रचित् वृत्तिर्प्राप्ता अस्ति मया। काङ्ग्रेचुलेशन्स् महोदय। भवत्यः अपि पठन्तु, भवत्यः अपि प्राप्नुवन्ति। बहु सम्यक् अस्ति। अयं कार्यक्रमः बहु कठिनमपि नास्ति। केवलं संस्कृतं भवत्यः किञ्चित् सम्यक् पठन्तु, सम्यक् वदन्तु। संस्कृतं भाषा सर्वदा मुखे भवेत्। मुखे सर्वदा भाषा अस्ति चेत् पुनः धातुरूपादीनां कण्ठस्थी भवति चेत् तत्र भवत्यः अपि यतन्ताम्। ज्ञातवती? आम् महोदय। हरि आम् ओम्। महोदय। भवत्यः यतन्ताम्। भवनापि वदन्ति। न श्रूयते महोदय। सम्यक्तया। हरि ओम्। स्पष्टतया न श्रूयते महोदय। श्रूयते? न। अपि न श्रूयते महोदय।
हरि ओम, श्रूयते? आं महोदय। अद्य वृष्टिर्जाता खलु, अद्यतः नेट्वर्क् समस्या भवति। भवतीनामपि तत्र वृष्टिरभवत् वा आम् आम् स्वस्वपरिसरेषु? आं महोदय अत्र अभवत्। महती वृष्टिरासीत् अद्य। तर्हि वयम् अद्य एकं पाठं पठामः। पाठस्य नाम अस्ति सुखदः नववत्सरः। पाठस्य नाम किमस्ति? सुखदो नववत्सरः। नववत्सरः। तत्र सुखदो इत्यत्र सन्धिः अस्ति। महोदय स्क्रीन् न दृश्यते। सन्धिम् ओहो, दृश्यते खलु? हरि ओम्। आं दृश्यते। आम् महोदय। पाठस्य नाम अस्ति आम् महोदय। पाठस्य नाम अस्ति सुखदः नववत्सरः। सुखदः नववत्सरः। अत्र सुखदः इत्यत्र सन्धिः अस्ति। वयं सन्धिम् अकृत्वा पठामः। ज्ञायते? सन्धिम् अकृत्वा वयं पठामः। पाठस्य नाम अस्ति सुखदः नववत्सरः। सुखदः नाम सुखं सुखपूर्णः। ददाति इति। सुखं ददाति इति सुखदः अर्थात् सुखदायी। सुखदायी नववत्सरः। नूतनं वर्षं भवति नववत्सरः। जायते? सुखदः इत्यत्र का विभक्तिरस्ति? प्रथमविभक्तिः अस्ति। प्रथमा विभक्तिः। किं लिङ्गम्? पुंलिङ्गम्। पुंलिङ्गम्। किं वचनम्? एकवचनम्। एकवचनम्। एकवचनं। तथैव नववत्सरः इत्यत्रापि पुंलिङ्गम् पुंलिङ्गम् एकवचनम्। एकवचनम्। एकवचनं प्रथमविभक्तिः। प्रथमा विभक्ति च। किं वदति वयं पश्यामः। अद्यापि उमेशः सूयं कार्यालयं विलम्बेनैव समागतः। अद्यापि उमेशः सूयं कार्यालयं विलम्बेनैव समागतः। किं वा कुर्यात्? सः प्रातःकालीनः सर्वसमयस्तु दैनिककृत्यानां सम्पादने एव व्यतीतो भवति। तस्य भोजनस्यापि समुचिता व्यवस्था गृहे न प्रवर्तते। यदि तस्य अनुजस्य पत्नी प्रतिमा भोजनं निर्मायात् तदा तु समीचीनम्। अन्यथा सः तु बुभुक्षितः एव कार्यालयं समागत्य तत्र यथा कथञ्चित् बुभुक्षां शमयेत्। किं महोदय? न श्रूयते। तु एकवारं न श्रूयते। अहं पठामि वा?
अद्यापि उमेशः स्वीयं कार्यालयं विलम्बेन एव समागतः। किं वा कुर्यात् सः? प्रातः विलम्बेनैव समागतः। सन्धिं कृत्वा पठामि वा? अद्यापि उमेशः स्वीयं कार्यालयं विलम्बेन एव समागतः। किं वा कुर्यात् सः? प्रातःकालीनः सर्वः समयः वा इति नास्ति, वा इति अस्ति। किं? किं वा कुर्यात् सः? किं वा कुर्यात् सः? प्रातःकाली वा इति नास्ति, वा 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 हम्म, किं किं वा वा कुर्यात् कुर्यात् सः? सः? प्रातःकालीनः सर्वः समयस्तु दैनिककृत्यानां सम्पादने एव व्यतीतो भवति। तस्य भोजनस्य अपि समुचिता व्यवस्था गृहे न प्रवर्तते। भोजनस्यापि तस्य भोजनस्यापि यथा लिखितं तस्य भोजनस्यापि समुचिता व्यवस्था गृहे न प्रवर्तते। यदि तस्य अनुजस्य पत्नी प्रतिमा भोजनं निर्मायात् तदा तु समीचीनम्, अन्यथा सः तु बुभुक्षितः एव कार्यालयं समागत्य तत्र यथा कथञ्चित् बुभुक्षां शमयेत्। महोदय, प्रथमे वाक्ये अद्यापि उमेशेन स्वीयं कार्यालयं विलम्बेन एव समागतं भवितुं शक्यते वा? उमेशः समागतः इति भविष्यति खलु। उमेशः समागतः, अत्र समागतः इत्यत्र क्तप्रत्ययः अस्ति खलु। हरि ओम्। आमाम्। क्तप्रत्ययः अस्ति। क्तप्रत्ययः कस्मिन् अर्थे? गमनार्थक धातोः अस्ति। कस्मात् धातोः अस्ति? गमनार्थक धातुः। गमनार्थक धातोः अस्ति। तर्हि अत्र गमनार्थक धातोः योगे कर्तृवाच्येऽपि क्तप्रत्ययः भवति। ज्ञातम्? वस्तुतस्तु क्तप्रत्ययः प्रायः कर्मवाच्ये अथवा भाववाच्ये भवति, परन्तु गमनार्थकात् धातोः कर्तृवाच्ये अपि प्रत्ययः भवति। यदा कर्तृवाच्ये क्तप्रत्ययः भवति तदा सः कस्य विशेषणं भवति? कर्तुः। कस्य विशेषणं भवति? कर्तुः विशेषणं भवति। अत्र कर्ता कः अस्ति? उमेशः। कर्ता कः? उमेशः। उमेशः कर्ता। अतः उमेशः अत्र किं लिङ्गम् अस्ति? पुंलिङ्गम् अस्ति। पुंलिङ्गम्। किं वचनम् अस्ति? एकवचनं। किं वचनम् अस्ति? एकवचनम् अस्ति। तथैव अत्रापि समागतः किं लिङ्गम्? पुंलिङ्गम् एकवचनं च अस्ति। ज्ञातवती? आम्। साधु, शोभनम्। तर्हि किं वदति? अद्यापि उमेशः विलम्बेनैव समागतः। कः समागतः? उमेशः समागतः। उमेशः समागतः। कुत्र समागतः? कार्यालयं समागतः। स्वीयं कार्यालयं समागतः। कुत्र समागतः? स्वीयं कार्यालयं समागतः। उमेशः स्वीयं कार्यालयं समागतः। कदा समागतः? अद्य।
अद्य कथं समागतः। समागतः? अद्य समागतः। अद्य समागतः। कथं समागतः? न श्रूयते। विलम्बेन एव श्रूयते। न श्रूयते महोदय। हरि ओम श्रूयते? आं श्रूयते। श्रूयते इदानीम्। अस्तु। क्रियासक्तः कथं समागतः? विलम्बेन एव समागतः। समागतः। किं वा कुर्यात् सः? सः किं वा कुर्यात्? प्रथमवाक्यस्य अर्थः स्पष्टः अस्ति? किम्? महोदय हरि ओम्। अन्येपि वदन्तु। दीपान्विता भगिनी, भवत्याः अर्थः स्पष्टः अस्ति? आं महोदय। अस्तु, शोभनम्। किं वदति? किं वा कुर्यात् सः? से की वा कुर्वे? प्रातःकालीनः सर्वः समयस्तु दैनिककृत्यानां सम्पादने एव व्यतीतो भवति। कः व्यतीतो भवति? प्रातःकालीनः सर्वः समयः। प्रातःकालीनः सर्वः समयः व्यतीतो भवति। प्रातःकालीनः सर्वसमयः कथं व्यतीतो भवति? प्रातःकालीनः सर्वः समयस्तु दैनिककृत्यानां सम्पादने एव व्यतीतो भवति। दैनिककृत्यकर्माणां सम्पादने एव व्यतीतो भवति। अस्माकं प्रातः उत्थाय दैनन्दिन नित्यकर्म कानिचन नित्यकर्माणि भवन्ति खलु। मुखप्रक्षालनं, दन्तप्रक्षालनं, पुनः किञ्चित् भोजनम् इत्यादिकं भवति खलु। दैनन्दिन नित्यकर्म दैनिककृत्यानां सम्पादने एव व्यतीतो भवति। अर्थः स्पष्टो अस्ति? आं महोदय। महोदय अत्रापि त प्रत्ययः अस्ति। समयः व्यतीतो भवति। प्रातःकालीनः सर्वः समयः एव व्यतीतो भवति। तस्य भोजनस्यापि समुचिता व्यवस्था गृहे न प्रवर्तते। कुत्र न प्रवर्तते? गृहे न प्रवर्तते। गृहे न प्रवर्तते। गृहे न प्रवर्तते। गृहे किं न प्रवर्तते? भोजनस्यापि समुचिता व्यवस्था गृहे न प्रवर्तते। न कस्य भोजनस्य समुचिता व्यवस्था गृहे न प्रवर्तते? उमेशस्य भोजनस्य समुचिता व्यवस्था गृहे न प्रवर्तते। उमेशस्य भोजनस्य समुचिता व्यवस्था गृहे न प्रवर्तते। या अर्थः स्पष्टः अस्ति? आं महोदय। सम्यक्। तस्य भोजनस्यापि समुचिता व्यवस्था गृहे न प्रवर्तते। यदि तस्य अनुजस्य पत्नी प्रतिमा भोजनं निर्मायात् तदा तु समीचीनम्। अन्यथा सः तु बुभुक्षा एव कार्यालयं समागत्य तत्र यथा कञ्चित् बुभुक्षां शमयेत्। कः भोजनं निर्मयात्?
यदि तस्य अनुजस्य पत्नी उमेशस्य प्रतिमां अनुजस्य भोजनं पत्नी निर्मायात् प्रतिमा अर्थात् भोजनं निर्मायात्। उमेशास्ति माता तस्य अनुजः अस्ति, तस्य अनुजस्य या पत्नी तस्याः नाम का, तस्याः नाम किमस्ति? प्रतिमा। अनुजस्य प्रतिमा। प्रतिमा एव किं करोति? भोजनं निर्माति। भोजनं निर्माति। तदा तु समीचीनं, तदा समीचीनमस्ति। परन्तु अन्यः तु भुक्षितः एव कार्यालयं समागत्य तत्र यथा भुगामयेत्। अर्थः स्पष्टः अस्ति? आम् महोदय। अर्थात् आम् महोदय। अत्र पाठे यावत् पठितम् अत्र अस्माभिः किं ज्ञातमस्ति? अस्मिन् पाठे नायकः यः अस्ति तस्य नाम अस्ति उमेशः। उमेशः कृतं कर्म भवति, तत् कर्म सम्पाद्य स किं करोति? कार्यालयं गच्छति। कार्यालयं स प्रायः विलम्बेन एव गच्छति, यतोहि तस्य कर्म कर्तुं कोऽपि नास्ति, स्वयमेव करोति। एवमपि तस्य गृहे भोजनव्यवस्था अपि सम्यक् न भवति। कः पचति? तस्य अनुजस्य पत्नी, तस्य पत्नी भाइर्बहू, भाइस्त्री, अनुजस्नी प्रतिमा। सा कदाचित् भोजनं निर्माति, कदाचित् न निर्माति। तस्याः इच्छा भवति चेत् सा भोजनं निर्माति, अन्यथा निर्माति। तदा कार्यालयं गच्छति। न श्रूयते यदा महोदय। न निर्माति तदा न श्रूयते वा? क्षमारूपेण न श्रूयते। श्रूयते? आम् महोदय। साधु। तर्हि ज्ञातम् अस्य पाठस्य यः नाम अस्य कथायाः अस्मिन् पाठे नाम अस्यां पङ्क्तौ अस्माभिः पठितं तस्य अर्थः स्पष्टः अस्ति? आम् महोदय। आम् महोदय। सन्देहः स्पष्टः अस्ति। सन्देहः अस्ति वा? सन्देहः अंकिता भगिनी भवती ज्ञातवती? आम् महोदय। अंकिता भगिनी, आम् महोदय, अंकिता ज्ञातवती। भगिनी अस्ति? अंकिता भगिनी श्रूयते वा? साधु। दीपान्विता भगिनी, आम् महोदय। ज्ञातवती? आम्। अधुना किमुच्यते वयं पश्यामः। महोदय, अन्यथा सः तु बुभुक्षितः एव। अत्र तु त्वप्रत्ययः अस्ति। बुभुक्षितः एव। हाँ, अत्र समागत्य अन्यथा सः तु गमनार्थं न तत्र अत्र बुभुक्षितः अत्र अकर्मक बुभुक्षा अप- अकर्मकात् सः तु बुभुक्षितः एव गच्छति। अत्र अकर्मकः प्रयोगः अस्ति। भाववाच्ये
नाम क्ता प्रत्यययोगे इतोपि एकः नियमः अस्ति यदा भाववाच्य प्रयोगः भवति भाववाच्ये तु यदा अकर्मकः प्रयोगः भवति तदा कर्मवाच्येऽपि क्ता प्रत्ययः भवति। अन्यथा तर्हि इदानीं द्वितीयां पङ्क्तिं वयं पठामः। उमेशस्य पत्नी गृहे नास्ति, अतः एव सः गृहे निवसन् अपि पराधीनः एव वर्तते। अद्य प्रातः प्रवृत्ता घटना तस्य स्मृतिपथम् आगता। तस्य जननी प्रतिमायै रोषं प्रकटयन्ती अवदत् यत् कथं त्वं प्रातःकाले यथासमयम् उत्थाय भोजनमपि निर्मातुं न क्षमसे इति। परन्तु प्रतिमा अद्य स्पष्टमेव श्वश्रूम् उक्तवती, किं सर्वम् उत्तरदायित्वं मम एव वर्तते। यदि एवंविधा शीघ्रता अपेक्ष्येत तर्हि ज्येष्ठदेवरेण स्वपत्नी कथं न आनीयेत। एकवारं पठतु देविका भगिनी। उमेशस्य पत्नी गृहे नास्ति, अतः एव सः गृहे निवसन्नपि पराधीनः एव वर्तते। अद्य प्रातः प्रवृत्ता घटना तस्य स्मृतिपथम् आगता। तस्य जननी प्रतिमायै रोषं प्रकटयन्ती अवदत् यत् कथं त्वं प्रातःकाले यथासमयम् उत्थाय भोजनमपि निर्मातुं न क्षमसे इति। परन्तु प्रतिमा अद्य स्पष्टमेव श्वश्रूम उक्तवती, किं सर्वम् उत्तरदायित्वं मम एव वर्तते। श्वश्रूम उक्तवती, किं सर्वम् उत्तरदायित्वं मम एव वर्तते। यदि एवंविधा शीघ्रता अपेक्षेत तर्हि ज्येष्ठदेवरेण स्वपत्नी कथं न आनीयेत्। आनीयेत उमेशस्य पत्नी गृहे नास्ति। का गृहे नास्ति? उमेशस्य पत्नी गृहे नास्ति। गृहे का नास्ति? उमेशस्य पत्नी गृहे नास्ति। अतः एव निवसन् अपि पराधीनः एव वर्तते। गृहे निवसन् अपि वर्तते। उमेशः गृहे निवसन् अपि पराधीनः एव वर्तते। अपि पराधीनः एव वर्तते। प्रवृत्ता घटना तस्य स्मृतिपथम् आगता। तस्य स्मृतिपथम् आगता। उमेशस्य स्मृतिपथम् आगता। आगता। कस्य स्मृतिपथम् आगता? घटना आगता। प्रातः प्रवृत्ता घटना ज्ञायते। खलु? महोदय, अत्र वाक्यस्य स्ट्रक्चर् कथं भवति?
अद्य प्रातः प्रवृत्ता घटना तस्य स्मृतिपथम् आगता। अद्य प्रातः प्रवृत्ता घटना तस्य स्मृतिपथम् आगता। घटना आगता, प्रवृत्ता नाम जाता, घटना तस्य स्मृतिपथम् आगता। वाक्यं तु सम्यक् एव अस्ति। स्मृतिपथे एवं भवितुं शक्यते, तस्य स्मृतिपथे आगता। स्मृतिपथं न, पथे न भवति, गम धातु स्मृतिपथम्। गम धातु जन्म तो स्मृति प्रथम हो गया। प्रवृत्ता घटना आगता अस्ति, घटना आगता, कुत्र आगता? स्मृतिपथम् आगता। आम्। अर्थः स्पष्टः अस्ति? आं महोदय। तस्य जननी प्रतिमायै रोषं प्रकटयन्ती अवदत्। प्रकटयन्ती इत्यत्र कः प्रत्ययः अस्ति? क्षत्रि प्रत्यय। शक्नोति वा? क्षत्रि क्षत्रि प्रत्यय। प्रत्ययः। आम्। तस्य जननी, कस्य जननी? उमेशस्य जननी। जननी। उमेशस्य जननी प्रतिमायै रोषं प्रकटयन्ती अवदत्। कस्यै रोषं प्रकटयन्ती अवदत्? प्रतिमायै रोषं प्रकटयन्ती अवदत्। प्रतिमायै रोषं प्रकटयन्ती अवदत् यत् कथं त्वं प्रातःकाले यथासमयम् उत्थाय भोजनम् अपि निर्मातुं न क्षमसे। कथं त्वम्, अत्र त्वं नाम कः इष्टः अस्ति? त्वं पदेन कः इष्टः? प्रतिमा। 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 कथं त्वं नाम भोः प्रतिमे। प्रातःकाले, प्रातः यथासमयम् उत्थाय भोजनमपि न क्षमसे इति। यतोहि उमेशस्य पत्नी गृहे नास्ति। उमेशस्य पत्नी कथं गृहे नास्ति तत् वयं परं पश्यामः। उमेशस्य पत्नी गृहे नास्ति एतत् जानातु। यदि कस्यचित् पुरुषस्य गृहे पत्नी न भवति चेत् तस्य सा गृहे पराधीनः एव भवति। यतोहि यदा एकस्य पुरुषस्य विवाहः भवति तस्य उत्तरदायित्वं का स्वीकरोति? तस्य पत्नी एव तस्य उत्तरदायित्वं स्वीकरोति। तस्य पत्नी यथा तस्य सेवादिकं करोति न कोऽपि अन्यः गृहस्थः। अतः यतोहि उमेशस्य पत्नी गृहे नास्ति। अतः उमेशः गृहे पराधीनः एव अस्ति। पराधीनः नाम सा किमपि तत्र वक्तुं न शक्नोति यत् मह्यम् एतद् अपेक्षते इति सा वक्तुं न शक्नोति। अतः सः गृहे पराधीनः एव तिष्ठति। अनुजस्य पत्नी यदा भोजनं निर्माति तदा सः खादति, यदा न निर्माति तदा सः बुभुक्षितः एव कार्यालयम् आगच्छति। अर्थः स्पष्टः अस्ति? आं महोदय। महोदय। अनुजस्य पत्नी प्रातःकाले यथासमयं न उत्तिष्ठति। अतः यथासमयम् उत्थाय भोजनमपि निर्मातुं न क्षमसे। परन्तु प्रतिमा अद्य स्पष्टमेव श्वश्रूम् उक्तवती। का उक्तवती? श्वश्रूम् उक्तवती। श्वश्रूम् उक्तवती। न, प्रतिमा उक्तवती। परन्तु प्रतिमा अद्य स्पष्टमेव श्वश्रूम् उक्तवती। प्रतिमा तार शाশুড়িকে বলেছে, বুঝতে পেরেছো?
क्षमा से का उक्तवती शब्दस्य अर्थ किम्? महोदय, क्षमा से शब्दस्य अर्थ किम्? क्षमा से इति, क्षमा से क्षमा से মানে পারো না, न ক্ষমতে মানে হচ্ছে তুমি পারো, ক্ষমতে মানে তুমি পারো। अत्र न क्षमसे তুমি কি পারো না, যেহেতু ত্বম আছে মধ্যম পুরুষ এক বচন, তাই এখানে ক্ষমসে, क्षमते क्षमेते क्षमन्ते क्षमसे त्वम क्षमसे। यादवती आम हरिओम। शक्नुम शक्नुम और क्षमा से समार्थक शब्द মানে সক্ষম না হয় এরকম এরকম টাইপের। शक्नुम সক্ষম নয়, তুমি কি পারো না, शक्नुम সক্ষম মানে তুমি क्षमा পারো না से আর কি, তুমি কি পারো না। হ্যাঁ, না শক্নোষি এটা দিলেও হবে, आम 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 ভোজন নির্মাতুম ন শক্নোষি এটা দিলেও হবে, আবার ক্ষমাসে এটা দিলেও হবে, একই অর্থ। अस्तु अस्तु हम्म। का उक्तवती, प्रतिमा उक्तवती, काम उक्तवती, काम सस्यम् उक्तवती, মুক্তবতী वस्त्रों শস্যম মুক্তবতী। किम उक्तवती, किम सर्वम उत्तरदायित्वम मम एव वर्तते। সবকিছু দায়িত্ব কি, বাড়িতে যারা মহিলাদের সঙ্গে শাশুড়ির যখন ঝগড়া হয়, অনেক সময় মহিলারা বলে সবকিছু দায়িত্ব কি আমার মাথার উপরে চাপানো আছে নাকি, সবকিছু আমাকে দেখতে হবে, এবং উচ্চতে নেবা। আম মহোদয়। तर्हि किं सर्वम् उत्तरदायित्वं मम एव वर्तते। यदि एवं विधा शीघ्रता अपेक्ष्येत तर्हि ज्येष्ठदेवरेण स्वपत्नी कथं न आनीयेत। यदि प्रातः प्रातः भोजनम् अपेक्षते, सर्वम् अपेक्षते, तर्हि मम ज्येष्ठदेवरः कथं न स्वपत्नीम् आनयति। अतः ज्येष्ठदेवरः नाम भासुर, ज्येष्ठदेवरा नाम हरि ओम भासुर। श्रूयते, भासुर। आम महोदय। तर्हि यदि एवं विधा शीघ्रता अपेक्षते तर्हि ज्येष्ठदेवरेण स्वपत्नी कथं न आनीयेत। अर्थः स्पष्टः अस्ति। आम महोदय। पदपरिचयः सर्वत्र अस्ति, कुत्रापि नूतनः शब्दः अस्ति वा, अथ जानाति इति। মানে अत्र हरि तु ओम। कर्मवाच्य अस्ति वाक्यं। कर्मवाच्य अस्ति। ज्येष्ठदेवरेण स्वपत्नी कथं न आनीयेत। इदानीं तदनन्तरं वयं पठामः। प्रतिमायाः एकस्य समाकरणस्य मानकम् अन्तःस्थलवचनं वर्णीभूतम्। प्रायः प्रतिमा यथार्थमेव कथयति। अन्ततः कियत् पर्यन्तम् अहं परान् अवलम्ब्य भारः इव भवेयम्। जीवनस्य सम्बन्धः अपि विचित्रः एव भवन्ति। अतः स्वार्थसमूहं जानन् परं प्रभावन्ति। हरि ओम्। श्रूयते? दीपान्विता भगिनी, भवती पठतु एकवारम्। दीपन भगिनी बियते को आम् महोदय। प्रतिमायाः एकस्य वचनस्य समाकलनात् उमेशस्य मानसं
अन्तस्तलपर्यन्तं यमीभूतं प्रातः व्रणीभूतं प्रायः प्रतिमा यथार्थमेव कथयति। अन्ततः कियत्पर्यन्तम् अहं परान् अवलम्ब्य भारः इव भवेयम्। जीवनस्य परान् अवलम्ब्य जीवनस्य सम्बन्धाः अपि परान् जीवनस्य सम्बन्धाः अपि विचित्राः एव भवन्ति। अत्रापि स्वार्थसमूहानां जालानि परस्परं सन्नद्धानि भूत्वा सम्बन्धान् प्रभावयन्ति। उमेशः अनुजस्य रमेशस्य कृते किं न कृतवान् अथवा साम्प्रतमपि किं न करोति। न श्रूयते महोदय। इदं श्रूयते? श्रूयते। साम्प्रतं तु अस्तु, एतावदेव। साम्प्रतं सम्यक् अस्ति। एतत् मास्तु। प्रतिमायाः एकस्य कारणात् अर्थात् प्रतिमायाः उमेशस्य मानसम् उमेशस्य मनः अन्तःस्थलपर्यन्तं व्रणीभूतम् अन्तःस्थलपर्यन्तं व्रणीभूतं। व्रणीभूतं नाम व्रणीभूतमस्य अर्थः कः? ক্ষত হয়েছে। ক্ষত হয়েছে। उमेशस्य किं व्रणीभूतं? मानसं व्रणीभूतं। उमेशस्य मानसं व्रणीभूतम्। अस्याः चरित्वा प्रतिमायाः एतस्य वचनस्य श्रुत्वा उमेशस्य मानसम् अन्तःस्थलपर्यन्तं व्रणीभूतम्। प्रतिमायाः एतद् वचनं श्रुत्वा एतद् वचनं श्रुत्वा उमेशस्य मनः व्रणीभूतम्। अर्थात् उमेशस्य मनः अतीव खिन्नः अभवत्। स अतीव कष्टम् अनुभूतवान् अस्ति। कः कष्टम् अनुभूतवान् अस्ति? उमेशः। कः कष्टम् अनुभूतवान्? उमेशः। सः इदानीं खेदम् अनुभवन् किं वदति वयं पश्यामः। माया प्रतिमा यथार्थमेव कथयति। प्रतिमा यथार्थमेव कथयति। अन्ततः कियत् पर्यन्तम् अहं परान् अन्ततः कियत् पर्यन्तम् अहं
ভাতः ইব ভবেয়ম। অর্থাৎ বলছে প্রায় প্রতিমা ঠিকঠাক দিন আর অন্যকে অবলম্বন করে বাঁচবো, অন্যের উপরে আশ্রয় করে থাকবো। অর্থ স্পষ্ট अस्ति? आं महोदय। सम्बन्धः अपि एव भवति। के विचिताः भवन्ति? जीवनस्य सम्बन्धाः अपि विचित्राः एव भवन्ति। जीवनस्य सम्बन्धः अपि विचित्राः एव भवन्ति। अत्रापि स्वार्थसमूहानां जालानि परस्परं सन्नद्धानि भूत्वा सम्बन्धान् प्रभावयन्ति। स्वार्थ समूहानां जालानि মানে কি, স্বার্থ সমূহের যে জাল পাশ, তাতে পরস্পর আবদ্ধ হয়ে নিজেদের যে সম্পর্ক, সেই সম্পর্কেই প্রভাবিত করে। যেমন দেখো এখানে কি হয়েছে, উমেশের যে ভাইয়ের স্ত্রী প্রতিমা, উমেশের যে ভাই, তার নিজের ভাই, এখানে দেখো তার ভাইও তার বউয়ের এই সমস্ত কাজের মধ্যেও কিছু বলতে পারছে না। যে জীবনের সম্বন্ধ হচ্ছে খুবই বিচিত্র। এখানে নিজের স্বার্থের কারণে, স্বার্থের যে পাশ, সেই জালে আমরা সকলে আবদ্ধ হয়ে গিয়ে কি করি, নিজেদের যে সম্পর্ক, সেই সম্পর্ককে অনেক সময় কি করে, ওই জাল আমাদের উপরে প্রভাব ফেলে। তাই তো? বুঝতে পেরেছো? অর্থ স্পষ্ট আছে? आं महोदय। अत्रापि स्वार्थसमूहानां जालानि परस्परं सन्नद्धानि भूत्वा सम्बन्धान् प्रभावयन्ति। उमेशः अनुजस्य रमेशस्य कृते किं किं न कृतवान्, अथवा साम्प्रतमपि किं किं न करोति। साम्प्रतं तु रमेशस्य परिवारस्थाः एव तत्कृते स्वकीयजनाः बभूवुः। तस्य दृष्ट्या स्वपरभेदः एव न विद्यते। गृहस्य दैनिकव्ययविषये अपि सः कदापि कृपणतां न प्रकटितवान्। तथापि सत्यं तु इदमेव अभवत् यत् साम्प्रतं रुधिरसम्बन्धाः अपि स्वार्थप्रेरिताः अजायन्त। सुपर्णा भगिनी, जयश्री भगिनी, भवती पठतु एकवारम्। उमेशः अनुजस्य रमेशस्य कृते किं किं न कृतवान्, अथवा कृते इति नास्ति, कृते इति नास्ति, कृते कृते नास्ति, कृते कृते किं किं न कृतवान्, अथवा साम्प्रतम् अपि किं किं न करोति। साम्प्रतिं तु रमेशस्य साम्प्रतं तु रमेशस्य परिवारस्थाः एव तत्कृते स्वकीयजनाः बभूवुः। तस्य दृष्ट्या स्वपरभेदः एव न विद्यते। गृहस्य दैनिकव्ययविषये अपि सः कदापि कृपणता दैनिकव्ययविषये अपि सः कदापि कृपणतां न प्रकटितवान्। तथापि न प्रकटितवान्।
न प्रकटितवान् तथापि तथापि স্যার ওটা দেখা तथापि হুম দেখা যাচ্ছে না? না মানে ওই জায়গাটা ওই ইয়েও হয়ে আছে মানে দন্তস্বর পরে কি আছে ওটা বুঝতে পারছি না तथापि सत्यम আচ্ছা सत्यम तथापि सत्यं तु तिदमेव अभवत् यत् साम्प्रतं रुधिरसम्बन्धाः अपि स्वार्थप्रेरिताः अजायन्त अजायन्त स्वार्थप्रेरिताः अजायन्त स्वार्थप्रेरिताः अजायन्त प्रेरिताः अजायन्त प्रेरिताः प्रेरिताः अजायन्त स्वार्थ इति न स्वार्थ स्वार्थ। प्रेरिताः अजायन्त स्वार्थप्रेरिताः अजायन्त स्वार्थ प्रेरिताः अजायन्त किमुच्यते उमेशः अनुजस्य रमेशस्य कृते किं किं न कृतवान् अर्थात उमेशः अस्ति ज्येष्ठ भ्राता अनुजः अस्ति कनिष्ठ भ्राता सः उमेशः तस्य अनुजस्य कृते किं किं न कृतवान् ज्येष्ठ भ्राता अनुजस्य कृते किं किं न कृतवान् अथवा साम्प्रतमपि सम्प्रति अधुनापि किं किं न करोति बहु किमपि करोति साम्प्रतं तु रमेशस्य परिवारस्थाः एव तत्कृते स्वकीयजनाः बभूवुः कस्य कृते स्वकीयजनाः बभूवुः रमेशस्य कृते उमेशस्य स्वकीय स्वकीय रमेशस्य उमेशस्य कृते स्वकीयजनाः बभूवुः के स्वकीयजनाः बभूवुः रमेशस्य परिवारस्थाः जनाः रमेशस्य परिवारस्थाः जनाः तस्य एव उमेशस्य तस्याः कृते उमेशस्य कृते स्वकीयजनाः बभूवः स्वकीयजनाः बभूवुः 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 अर्थ स्पष्ट অর্থাৎ উমেশ খেদ করে বলছে যে এই ছোট ভাইয়ের জন্য আমি কি না করেছি আজও আমি কি না করছি তার বাড়ির লোকেরা তো আমার নিজেরই মানুষ তস্য দৃষ্টিয়া स्वपरभेदः एव न विद्यते कस्य दृष्ट्या स्वपरभेदः न विद्यते उमेशस्य दृष्ट्वा स्वपरभेदः एव न विद्यते दृष्ट्या उमेशस्य दृष्ट्या स्वपरभेदः नास्ति स्वनाम निज आत्मा पर न परा इत्यर्थ अर्थात निजेर और पर আপন পর এই ভেদ তার কাছে নেই तस्य दृष्ट्या अर्थात तस्य सर्वे एव आत्मीयाः स्वकीयजनाः उक्तवान् खलु सर्वे तस्य तस्य स्वपरभेदः नास्ति गृहस्य दैनिक व्यय विषये अपि स कदा कृपणतां न प्रकटितवान् कः कृपणतां न प्रकटितवान् उमेशः कृपणतां न प्रकटितवान् कृपणतां न प्रकटितवान् कस्मिन् विषये गृहस्य दैनिक व्यय विषये उमेशः कदापि कृपणतां न प्रकटितवान् दैनिक व्यय विषये
स कदापि कृपणां प्रकटितवान्। तथापि सत्यं तु इदमेव अभवत् यत् साम्प्रतं धीरन्धः अपि स्वतः प्रेरितः परन्तु न श्रूयते महोदय। हरि ओम्। आं श्रूयते इदानीम्। इदानीं श्रूयते खलु? आम्। किमुच्यते? तथापि सत्यं तु इदमेव भवत् यत् साम्प्रतं रुधिरसम्बन्धः, रुधिरं नाम রক্তের সম্বন্ধ। রক্তের সম্বন্ধ কি হয়েছে? স্বার্থ প্রেরিতাः জায়ন্ত। আজকাল রক্তের সম্পর্কের মানুষেরাও কি হয়ে যাচ্ছে? স্বার্থপর হয়ে যাচ্ছে। কি হয়ে যাচ্ছে? स्वार्थपर हয়ে যাচ্ছে। स्वार्थ प्रेरिताः अजायन्त। अर्थ स्पष्ट अस्ति? आम्। कार्यालये अपि तस्य मानसं कार्ये स्थिरतया न प्रावर्तत। सः समस्ते दिवसे विषण्णः उदासीनः व्याकुलश्च परिलक्ष्यते। अद्य तु अनुजभार्यया प्रतिमया प्रोक्तानि वचनानि तस्य स्मृतिपथे वारं वारं नृत्यन्ति। कार्यालयानि सम्पाद्य सः गृहं न प्रतिनिवृत्तः। व्यर्थमेव विधाय कस्मिंश्चित् भोजनालये रात्रौ 10 वादनानन्तरम् एव सः गृहम् अगच्छत्। अंकिता भगिनी श्रूयते? आम् महोदय। पठतु एकवारम्। कार्यालये अपि तस्य मानसं कार्ये स्थिरतया न प्रावर्तत। सः समस्ते दिवसे विषण्णः उदासीनः व्याकुलश्च परिलक्ष्यते। अद्य तु अनुजभार्यया प्रतिमया अनुजभार्यया भार्यया न भार्यया अनुजभार्यया प्रतिमया प्रोक्तानि वचनानि तस्य स्मृतिपथे वारं वारं नृत्यन्ति। कार्यालये कार्याणि सम्पाद्य सः गृहं न प्रतिनिवृत्तः। इतस्ततः व्यर्थमेव भ्रमणं विधाय कस्मिंश्चित् भोजनालये भोजनं विधाय रात्रौ 10 वादनानन्तरमेव
सः गृहम् अगच्छत्। अर्थः स्पष्टः अस्ति? आम् महोदय। इदानीं श्रूयते खलु? आम् महोदय। श्रूयते? अर्थः स्पष्टं कथम् अभवत्? अहं तु न पाठितवान्। श्रूयते खलु? आम्। श्रूयते। इदानीम् अहम् अर्थं करोमि, शृणु। कार्यालये अपि तस्य मानसं कार्ये स्थिरतया न प्रावर्तत। कस्य मानसं स्थिरतया न प्रावर्तत? उमेशस्य उमेशस्य कार्ये मानसं स्थिरतया न प्रावर्तत। न प्रावर्तत। कुत्र तस्य मानसं स्थिरतया न प्रावर्तत? कार्यालये उमेशस्य मानसं कार्ये स्थिरतया न प्रावर्तत। कार्यालये न प्रावर्तत। उमेशस्य मानसं कार्ये स्थिरतया न प्रावर्तत। न प्रावर्तत। प्रावर्तत इत्यत्र वृत्तुवर्तने इति एकः धातुः अस्ति। वर्तते, वर्तेते, वर्तन्ते इति रूपं। वर्तते नाम थका, प्रवर्तते मने एकी, अर्थः समानः। न स्थिरतया न प्रावर्तत नाम तस्य कार्ये मनः नासीत् इत्यर्थः। कार्यालये कार्ये तस्य मनः स्थिरं नासीत्, मनः चञ्चलः आसीत्, चञ्चलम् आसीत्। मनः कीदृशम् आसीत्? चञ्चलम् आसीत्। कथम् आसीत्? सः समस्ते दिवसे विषण्णः, उदासीनः, व्याकुलश्च परिलक्ष्यते। समस्ते दिवसे उमेशः कीदृशः परिलक्ष्यते? विषण्णः, उदासीनः, व्याकुलश्च परिलक्ष्यते। विषण्णः नाम खिन्नः, उदासीनः नाम खामख्याली যেটা বলা হয়, उदासीनः। व्याकुलश्च अर्थात चंचल, व्याकुलश्च परिलक्ष्यते। अर्थः स्पष्टः अस्ति? अद्य तु अनुजभार्यया प्रतिमया प्रोक्तानि वचनानि तस्य स्मृतिपथे वारं वारं नृत्यन्ति। कानि नृत्यन्ति? अनुजभार्यया प्रतिमया प्रोक्तानि वचनानि तस्य स्मृतिपथे वारं वारं नृत्यन्ति। अनुजभार्यया प्रतिमया प्रोक्तानि वचनानि तस्य स्मृतिपथे वारं वारं नृत्यन्ति। अर्थः स्पष्टः अस्ति? महोदय स्पष्टम्। कार्यालय कार्याणि सम्पाद्य सः गृहं प्रति निवृत्तः। कः गृहं न प्रतिनिवृत्तः? कः गृहं न प्रतिनिवृत्तः? उमेशः गृहं न प्रतिनिवृत्तः। कार्यालय कार्याणि सम्पाद्य अर्थात कार्यालय कार्याणि समाप्य कार्यालयस्य कार्याणि यदा अभवन् तदानीं सः गृहं प्रति न गतः इत्यर्थः। सः गृहं न गतवान्। कः गृहं न गतवान्? उमेशः प्रतिनिवृत्तः नाम प्रस्थितः, नाम गेलो ना, प्रस्थान करलो ना, गृहेर प्रति से प्रस्थान करलो ना। इतस्ततः व्यर्थमेव भ्रमणं विधाय कस्मिंश्चित् भोजनालये भोजनं विधाय रात्रौ 10 वादनानन्तरमेव सः गृहम् अगच्छत्। इतस्ततः व्यर्थमेव भ्रमणं विधाय।
कुत्र व्यर्थं भ्रमणं विधत्तवान् सः इतस्ततः व्यर्थं भ्रमणं विधाय विधाय भ्रमणं कस्मिंश्चित् भोजनालये भोजनं विधाय नाम होटेल् भवति खलु तत्र कस्मिंश्चित् भोजनालये भोजनं कृत्वा रात्रौ 10 अनन्तरमेव नाम 10 परम् एव सः गृहम् अगच्छत्। अर्थः स्पष्टः अस्ति? महोदय गृहं समागतं तं दृष्ट्वा बालकाः ज्येष्ठः पितृभ्यः समागतः इति कथयन्तः तं परितः समावृत्य चाकलेहादिकं याचितुम् उद्यताः अभवन्। एतत् सर्वं तस्मै अपि रोचते स्म। एतेषां बालकानां सहवासेनैव सः निजं समस्तं दुःखं विस्मृत्य कथमपि प्रसन्नताम् अनुभवति स्म। यदा जननी तं भोजनार्थं स्पष्टतया प्रोक्तं यत् भोजनव्यवस्थां कृतवान् अस्मि। अहम् इतः परं प्रतिमया मम कृते भोजनसज्जीकरणविषये चिन्ता करणीया नास्ति इति। श्रेया भगिनी एकवारं गृहं समागतं तं दृष्ट्वा बालकाः ज्येष्ठः पितृभ्यः समागतः इति कथयन्तः तं परितः समावृत्य चाकलेहादिकं याचितुम् उद्यताः अभवन्। एतत् सर्वं तस्मै अपि रोचते स्म। एतेषां बालकानां सहवासेनैव सः निजं समस्तं दुःखं विस्मृत्य कथमपि प्रसन्नताम् अनुभवति स्म। यदा जननी तं भोजनार्थम् आहूतवती तदा तेन स्पष्टतया प्रोक्तं यत् अहं मम भोजनस्य पृथक् व्यवस्थां कृतवान् अस्मि। अतः इतः परं प्रतिमया मम कृते भोजनसज्जीकरणविषये चिन्ता करणीया नास्ति इति। गृहं समागतं तं दृष्ट्वा बालकाः ज्येष्ठः पितृभ्यः समागतः इति कथयन्तः तं परितः समावृत्य चाकलेहादिकं याचितुम् उद्यताः अभवन्। के चाकलेहादिकं याचितुम् उद्यताः अभवन्? बालकाः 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 याचितुम् उद्यताः अभवन्। गं दृष्ट्वा ते चाकलेहादिकं याचितवन्तः। उमेशं ज्येष्ठः दृष्ट्वा पितृभ्यः बालकाः दृष्ट्वा चाकलेहादिकं याचितुम् उद्यताः अभवन्। चाकलेहादिकं किमर्थम्? चाकलेहादिकं चॉकलेट चॉकलेट ऑफिस থেকে चॉकलेट সে বলছে যেটু চকলেট দাও এই আর কি। अर्थः स्पष्टः अस्ति? कुत्रापि सन्देहः अस्ति वा? परितः माने
तं परितः समावृत्य চারিদিকে, জেঠুর চারিদিকে। अच्छा জেঠুর চারিদিকে সকলে, জেঠু সকলে করে জেঠুর চারিদিকে সবাই গোল समावृत्य করে মানে গেছে। চারিদিকে বলছে তো সমাবৃত্য নাম ওই যে মানে তাকে ঘিরে নেওয়া আর কি, আবরণ দেওয়া। আর পরিতः বুঝতে समावृत्य পেরেছো? দুটো একসঙ্গে মানে চারিদিকে ঘিরে নেই। পরিতহ মানে হচ্ছে চারিদিক, সমাবৃত্ত মানে হচ্ছে ঘিরে নেওয়া। ঘিরে, হ্যাঁ হ্যাঁ ঠিক। বুঝতে পেরেছো? হুম परितः समावृत्य चाकलेहादिकं याचितुम् उद्यताः अभवन्। एतत् सर्वं तस्मै अपि रोचते स्म। कस्मै रोचते स्म? चाकलेहादिकं रोचते उमेशाय। আচ্ছা एगुली उमेशेर भालो। यत् तस्य अनुजस्य पुत्राः आगत्य तत्तः किं याचन्ते, चाकलेहादिकं याचन्ते, तत्सर्वं तस्मै उमेशाय रोचते स्म। एगुली उमेशेरो भालो लागतो। एतेषां बालकानां सहवासेनैव सः निजं समस्तं दुःखं विस्मृत्य कथमपि प्रसन्नताम् अनुभवति स्म। कः प्रसन्नताम् अनुभवति स्म? उमेशः कः प्रसन्नताम् अनुभवति स्म? उमेशः प्रसन्नता कदा कदा प्रसन्नताम् अनुभवति स्म? एतेषां बालकानां वासनैव प्रसन्नताम् अनुभवति स्म। एतेषां बालकानां सान्निध्यं प्राप्य सः अतीव आनन्दम् अनुभवति स्म। कः? उमेशः। এই ছোট ছোট ছেলে মেয়েরা যখন তাকে জেঠু জেঠু এসছে ভেবে, সে যখন মানে কি ধরো একটা বাড়িতে তোমাকে কেউ মানে তোমাকে এতটা কেয়ার করে না, কিন্তু যখন কেউ তোমাকে কেয়ার করে তখন তাদের প্রতি আমরা কি হই? শ্রদ্ধাশীল হই। তাদের প্রতি আমাদের একটা আলাদা প্রেম থাকে, ভক্তি থাকে, তাই না? তো সেই বালকেরাও, অন্যরা ওই বালকের মা ইত্যাদি তাকে যতটাই হিও ভাবলেও ওই বালকরা যেহেতু তাকে খুব ভালোবাসে, ওই এত কষ্টের মধ্যেও তার ওই জিনিসটা তাকে একটু আনন্দ দিত। অর্থ স্পষ্ট अस्ति? यथा जननी तं भोजनार्थम् आहूतवती। का आहूतवती? जननी आहूतवती। कथम् आहूतवती? भोजनार्थम् आहूतवती। भोजनार्थम् आहूतवती। यदा जननी तं भोजनार्थम् आहूतवती तदा तेन स्पष्टतया प्रोक्तं यत् अहं मम भोजनस्य पृथक् व्यवस्थां कृतवान् अस्मि। कः उक्तवान्? उमेशः उक्तवान्। किम् उक्तवान्? अहम् उमेशः मम भोजनस्य पृथक् व्यवस्थां कृतवान् अस्मि। আমি আমার খাবারের ঠিকঠাক ব্যবস্থা, একটা আলাদা ব্যবস্থা আমি করে নিয়েছি। अतः इतः परं प्रतिमया मम कृते भोजन सज्जीकरण विषये चिंता करणीया नास्ति। अतः इतः परं मम कृते प्रतिमया अहं मम भोजनस्य आगे का ना আমার নিজে করে আমি কি করি অর্থাৎ মহোদয়
हम्म, वक्ष्यामः भवति इति वयं वदामः। खलु न श्रूयते महोदय। हरि ओम श्रूयते? आं श्रूयते। श्रूयते हो? हम्म, हरि ओम। हेलो, आं महोदय। श्रूयते खलु? आं महोदय। आं श्रूयते। आं श्रूयते। वृष्टिर्भवति चेत् नेट्वर्क् बहु कष्टं ददाति। कुटीरशे हरि ओम। महोदय दृश्यते। अस्तु, इदानीं वयं किञ्चित् नाम इदानीं वाच्यपरिवर्तनं पश्यामः। भवत्यः ज्ञातवत्यः सन्ति खलु?
वाच्यपरिवर्तनम् आम् महोदय। अस्तु। शतम् इतः आरभ्यताम्। बुद्धिमान् बालः दीर्घं पाठं पठति। सुपर्णा भगिनी आदौ वदतु भवती। बुद्धिमान् बालः दीर्घं पाठं पठति। अस्य वाक्यस्य कर्मवाच्यपरिवर्तनं भवतु। बुद्धिमता बालेन दीर्घः पाठः पठ्यते। बुद्धिमान् दीर्घः पाठः पठ्यते। सम्यक्। अनन्तरं देविका भगिनी। तेजस्वी रविः सिन्धुम् ईक्षते। तेजस्वी रवेः सिन्धुम् ईक्षते। हम्म, तेजस्वी शब्द अस्ति। अस्य तृतीयाय तेजस्विना। रवि शब्द मुनि शब्दवत् तेजस् पठितवत्यः खलु। आम् मुनि मुनिना तेजस्विना तर्हि रवेः तेजस्विना रविना रवीना कर्मवाच्य परिवर्तनम्। तेजस्विना रवीना ईक्ष्यते। ईक्ष्यते। तेजस्विना रवीणा अरे न श्रूयते महोदय। बहु कष्टदायकः अद्य। प्रिया स्पष्टरूपेण न श्रूयते। इदानीं श्रूयते? महोदय श्रूयते। बहु कष्टं ददाति अद्य मह्यं नेट्वर्क्। आं दृश्यते खलु? आं दृश्यते। आं दृश्यते महोदय। किमुच्यते? ऋषिः पाणिनिः सूत्राणि लिखति। ऋषिः पाणिनिः सूत्राणि लिखति। अङ्के निवदतु। भवत्याम् अस्मिन् वर्गे वाच्यपरिवर्तनम् अभवत् खलु? हरि ओम्। आं महोदय। आम् महोदय। किञ्चित् रूपेण अभवत्, पूर्णरूपेण न अभवत्। वयं प्राथमिकस्तरे एव
पठितवत्यः। प्राथमिकस्तरे ज्ञातवत्यः। आमाम्। ओ, प्राथमिकस्तरे कः पाठितवान्? उत्तममहोदयः पाठितवान्। उत्तममहोदयः पाठितवान् खलु? तर्हि अहं वदामि यस्य अस्य वाक्यस्य ऋषिणा पाणिनिना सूत्राणि लिख्यन्ते। पाणिना सूत्राणि लिख्यन्ते। अस्वर्गे मध्यमस्तरे पर्याये भवतीभिः क्षत्रिप्रत्ययः सामासप्रत्ययः स्पष्टरूपेण न श्रूयते महोदय। न श्रूयते। मम बहु कष्टं यदि। हरि ओम्। प्रतिदिनं शुभोदय महोदय, छात्रीवत्ताय मह्यं तं गति। खलु? किं महोदय? किञ्चिदपि न श्रूयते महोदय। इदानीं श्रूयते? आं महोदय श्रूयते। आं श्रूयते। बहु कष्टं ददाति भो। अस्तु, वदतु। तर्हि शुभदीपमहोदय किं किं पाठितवान्? शुभदीप महोदय कर्तृवाच्य कर्मवाच्य वाच्यं पाठितवान्। कर्तृवाच्ये वाच्यपरिवर्तनं कारितवान्? आं महोदय, वासुदेव महोदय अपि पाठितवान्। वासुदेवमहोदयः अपि पाठितवान्। क्षत्रिप्रत्ययं सानप्रत्ययं किञ्चित् पाठितवान्। क्षत्रिप्रत्ययं सानप्रत्ययं किञ्चित् पाठितवान्। तर्हि अहं वाक्यं वदामि। यदा किञ्चित् नाम नेट्वर्क् समस्या भवति, अतः प्रेजेण्टेशन् अहं न करोमि। भवत्यः ध्यानेन वाक्यमस्ति। महोदय ऋषिः ऋषिः वाक्यं तु ঋষিনা পানিনিয়া ওইটা হবে। তারপরে কি ছিল? ऋषिः पाणिनिः सूत्राणि लिखति। ऋषिः पाणिनिः सूत्राणि लिखति। अच्छा, ऋषिणा पाणिनिना सूत्राणि लिख्यते।
হুম, আর এর আগের যেটা লিখ্যাতে হবে না, ঋষিণা পাণিনিনা সূত্রাণি লিখ্যন্তে। হুম, লিখ্যন্তে। आम्। सूत्राणि सन्ति अतः लिख्यन्ते। ও হ্যাঁ সূত্রাণি তাই লিখ্যন্তে। এর আগেরটা এটা ছিল तदनन्तरं লোভী आसीत् लोभी रावणः सीतां हरते। लोभी रावणः सीतां हरते। ও রাবণে না হবে লোভীটা কি লোভিনা লোভটা রাবণ আচ্ছা লোভিনা लोभिनी सीता लोभिना हरियते। रावणेन। हाँ, सीता हरियते। लोभिना रावणेन লোভিনা सीता রাবণেন সীতা ह्रियते। হ্রিয়তে কি ह्रियते ह्रियते। हरियते हाँ। हम्म, ह्रियते। अनन्तरमस्ति वाक्यं भगवान् रामः भगवन्तं रविं नमति। भगवान् रामः भगवन्तं रविं नमति। भगवतः रामेण भगवतः रामेण रविः नम्यते। ভগবতা হ্যাঁ রবি भगवता नमः। रामेण নম্যতে भगवता रामेण भगवान् रविः नम्यते। भगवता रामेण भगवान् रविः नम्यते। अनन्तरं सीता न श्रद्धालुः छात्रः भगवन्तं रामं वन्दते। श्रद्धालुः छात्रः भगवन्तं रामं वन्दते। श्रद्धालु न भवति वा? श्रद्धालुना छात्रेण छात्रेण भगवान् रामः वन्द्यते। छात्रः अस्ति वा? श्रद्धालुना छात्रेण श्रद्धालु छात्रः श्रद्धालुना छात्रेण। श्रद्धालुना छात्रेण भगवान् रामः वन्द्यते। वन्द्यते भगवान् रामः पत्रं पुष्पं फलं तोयं यः मे भक्त्या प्रयच्छति। किं महोदय? गीतायाः श्लोकः अस्ति। पत्रं पुष्पं फलं तोयं यः मे भक्त्या प्रयच्छति अस्ति खलु गीतायां। पत्रं पुष्पं फलं तोयं यः मे भक्त्या प्रयच्छति। हरि ओम। पत्रं पुष्पं फलं त्वया আরেকবার বলুন। पत्रं पुष्पं फलं तोयं यः मे भक्त्या प्रयच्छति। महोदय वाक्यं মায়া द्रष्टुं शक्नोमि वा? প্রয়চ্ছতে হবে তাই তো প্রয়চ্ছন্তে হবে মায়া করে দিয়ে তাই তো।
दृश्यते? आमाम् पत्रं पुष्पं त्वं यः मे भक्त्या प्रयच्छति। मीनिंग किम् अस्ति वाक्यस्य? পত্র মানে হচ্ছে বিল্বপত্র, ঠিক আছে। পুষ্প মানে ফুল, ফলম মানে হচ্ছে ফল, তোয়ম মানে হচ্ছে জল। পত্র, পুষ্প, ফল এবং জল, ঠিক আছে। ইহা যে, মে মানে হচ্ছে আমাকে, ভক্তিয়া ভক্তি ভরে দান করে। মেতে এখানে চতুর্থী বিভক্তি আছে, মহ্যম মে মানে কি আমাকে যে ভক্তিতে দান করে। প্রয়োচ্ছতি দানার্থক ধাতু আছে, তাই মেয়েতে এখানে চতুর্থী হয়েছে। বুঝতে পেরেছো? पत्रं पुष्पं फलं तोयं येन मे भक्त्या प्रदीयते। पुनः वदतु। पत्रं पुष्पं फलं तोयं येन मे भक्त्या प्रदीयन्ते। पत्रं पुष्पं फलं तोयं येन मे भक्त्या प्रदीयन्ते। अर्थः स्पष्टः अस्ति? ज्ञायते खलु? येन यः कर्ता, यः अस्ति कर्ता, यः प्रयच्छति जे दान करे। पत्रं पुष्पं फलं तोयम् इति आसीत् कर्म खलु, तर्हि यः इति तृतीयायां तस्य परिवर्तनं, यः येन। पत्रं पुष्पं फलं तोयम्, अस्य पत्रम् इति नपुंसकलिङ्गे अस्ति, पुष्पम् इति नपुंसकलिङ्गे अस्ति, फलम् इति नपुंसकलिङ्गे अस्ति, तोयम् इति नपुंसकलिङ्गे अस्ति खलु। किमुच्यते? पत्रं पुष्पं, तस्य प्रथमायामपि किम्? पत्रं पुष्पं फलं तोयम् येन मे भक्त्या प्रदीयन्ते। ज्ञातं खलु? आं महोदय। हरि ओम्। पुरुषः हि प्रकृतिजान् गुणान् भुङ्क्ते। पुरुषः हि प्रकृतिजान् गुणान् भुङ्क्ते। पुरुषेण हि प्रकृतिजान् गुणान् पुरुषेण हि जनैः गुणैः भुज्यन्ते। प्रकृतिजाः गुणाः भुज्यते। न पुरुषेण तो पुरुषेण हि प्रकृतिजाः गुणाः भुज्यते। भुज्यन्ते। पुरुषेण हि प्रकृतिजाः गुणाः भुज्यन्ते। भुज्यन्ते। भुज्यन्ते भवति खलु, यतः प्रकृतिजाः गुणाः इति बहुवचनमस्ति। लङ्कायां रामः रावणं जयति। लङ्कायां रामेण रावणः जियते। लङ्कायां रामेण रावणः जीयते। व्याधिः रुग्णं पीडयते। व्याधिना रुग्णः पीड्यते। व्याधिना रुग्णः
पीड्यते। धीमान् वैद्यः रुग्णं स्पृशति। धीमाता वैद्येन हिमाता वैद्येन वैद्येन रुग्णः रुग्णः स्पृश्यते। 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 वणिक् रूप्यकाणि गणयति। निजा रूप्यकाणि गण्यन्ते। गण्यन्ते। वैजा रूप्यकाणि गण्यन्ते। साधु। मातामही विपदं बोधति। मातामही अत्र विपदं बोधति। गुणिः भानुः लेखं लिखति। गुणी भानुः लेखं लिखति। किं भवति? गुणेन भानुना लेखः लिख्यते। भानुना लेखं लिख्यते। लेखः लिख्यते। मातामही विपदं बोधति। मातामह्य माता मातामह्य माता मातामह्य नद्यः मातामह्य विपद बुध्यते। मातामह्य बोध्यते। विपद बुध्यते। विपद बुध्यते। बुध्यते। विपद। अस्तु। बुध्यते। अद्य एतावदेव भवतु। बुध्यते। साधु। अस्तु अद्य एतावदेव भवतु। आं महोदय। धन्यवादाः।